स्थाने यजमानस्य गृहेण श्रीलक्ष्मी सहित सत्यनारायण स्वामी व्रत आरंभ समये महागणाधिपति पूजा अनन्तरे तदादौ शुद्ध्यर्थं वृद्ध्यर्थं शान्त्यर्थं अभ्युदयार्थं च महाधनैः सह कर्मण पुण्याः वाचनं करिष्ये। ॐ पुण्याहं दीर्घमायुरस्तु। गन्धद्वारान्तरादयामित्यपुष्टाङ्करेषुणीं सर्वभूतानां तामिहोपये श्रियं गन्धाः पान्तु आयनीते प्रायिने दुर्वारोहन्त पुष्पणीः तदाक्षमरीकाणि समग्रच्छ गृहायिने अक्षताः पान्तु आयुष्यमस्तु पुष्पाणि पान्तु सौमङ्गलं च अस्तु। स्वस्ति समक्रमास्तु कर्म समृद्धिरस्तु पुत्र समृद्धिरस्तु वेद समृद्धिरस्तु शास्त्र समृद्धिरस्तु धनधान्य समृद्धिरस्तु इष्ट सम्पदस्तु। शुभं शुचिः शुचिः स्वस्ति पुण्याः वाचना समृद्धिरस्तु वर्षशत सम्पूर्णमस्तु। परिबध्नामि रक्षमाचरमाचर ध्रुवं ते राजा वरुण ध्रुवं ते बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च ध्रुवम् रक्षाबन्धन मुहूर्त शुभ मुहूर्त सुप्रतिष्ठितमस्तु। सुमङ्गलैर्यं वधूरिमागं समेतवस्यत सौभाग्यमस्मै दत्तायातं विपरेतन येन बद्धो बले राजा दानवेन्द्रो महाबल तेन त्वं परिबध्नामि रक्षमा చలమాచల। వాచనము మీకు రక్ష అంటే సత్యనారాయణ స్వామి వ్రతం వరకు పసుపు కొమ్మ కట్టలేదు. పసుపు కొమ్మ కడితే మళ్ళీ విప్పాల్సి వస్తుంది. ఓన్లీ మేము దారం పెట్టాం, ఆ దారం ఉండొచ్చు. మీకు రక్ష, పూజకు రక్ష, పూజ చేసేదానికి మీకు రక్ష. తద్వారా జరగబోయే పూజ కలశ పూజ ఆదిత్యాది నవగ్రహ పూజ అయిపోయిన తర్వాత వ్రత కార్యక్రమం అనేది మొదలవుతుంది. సమావ్యాः వరుణకలశదేవతాభ్యో నమః ధ్యాన ఆవాహనాది షోడశోపచార పూజాంచ కరిష్యే. ఓం ఇమం మే వరుణస్వే తత్వాయామి బ్రహ్మణ వందనానసారాయతే శ్రీ వరుణకలశదేవతాభ్యో నమః ధ్యాయామి ధ్యానం।